ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अष्टाविंशतितमं दशकम्। अमृतमथने कालकूटाद्युत्पत्तिवर्णनम्। लक्ष्मी स्वयंवरवर्णनम्। अमृतोत्पत्तिवर्णनं च। गरलन्तरलानलं पुरस्तात् जलधेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थम्। विमथत्सु सुरासुरेषु जाता सुरभिस्ता मृषिशून्यधास्त्रिधामन्। हयरत्नमभूदथे भरत्नम् द्युतरुश्चाप्सरसः सुरेषु तानि। जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी। अमलामवलोक्य यां विलोलः सकलोऽपि स्पृहयां बभूव लोकः। वै दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारीत्। सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन्। अभिषेकजलानुपातिमुग्धत्वदपाङ्गैरवभूषिताङ्गवल्ली मणिकुण्डलपीतचेलहारप्रमुखैस्तामरादयोन्बभूषन्। वर्णस्रजमात्तभृङ्गनादां दधती सा कुचकुम्भमन्दयाना। पदशिञ्जितमञ्जुनूपुरा त्वां कलितव्रीलविलासमाससाद। गिरिशद्रुहिणादिसर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला। पुरसा तरसा ममानिथैनां भुवनानाञ्जननीमनन्यभावाम्। वधुरो विलसत्तदीक्षणश्रीपरिवृष्ट्या परिपुष्टमास विश्वम्। अतिमोहनविभ्रमा तदानीं मदयन्ती खलु वारुणी निराकात्। तमसः पदवीमदास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः। तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः। अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हरमारुतालयेश। इति श्रीमन्नारायणीये अमृतमथने कालकूटाद्युत्पत्तिवर्णनम् लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं चेति अष्टाविंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।